स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं क्रीडास्पर्धाः इति पाठस्य अभ्यासं पठामः। पाठस्य नाम क्रीडास्पर्धाः, एतस्य अभ्यासं पठामः। प्रथमः अभ्यासः उच्चारणं कुरुता। I will be repeating it twice. So first listen, second time please loudly pronounce it. Aham avam vayam. Aham avam vayam. Mam avam asman. Mam avam asman. Mama avayoho asmakam. मम आवयोः अस्माकं. त्वं युवां यूयं. त्वं युवां यूयं. त्वां युवां युष्मान्. त्वां युवां युष्मान्. तव युवयोः युष्माकं. तव युवयोः युष्माकम्. Aham avam vayam means I, avam we two, vayam we all, mam dvitiya vibhakti, it is said, to me, avam to both of us, asman to all of us. तुमको, तुम दोनों को, मुझको, हम दोनों को, हम सबको. Mama, my, avayoho both of ours, asmakam all ours. Tvam, mama means mera, avayoho हम दोनों का, अस्माकम हम सबका. त्वम युवाम यूयम you too, you all, तुम दोनों, तुम सभी. त्वाम युवाम युष्मान, to you, to both of you, to all of you. तुमको, तुम दोनों को, तुम सभी को. तव युवयोः युष्माकं, yours, both of yours, all of yours. तुम्हारा, तुम दोनों का, तुम सभी का. Like that it means. निर्देशानुसारं परिवर्तनं कुरुताम्. So as directed, please change. If it is told to change into the Bahuvachana, you should change into the Bahuvachana. If it is told to change Dvivachana, you will change Dvivachana. If it is Ekavachana, you will change it into Ekavachana. Aham kridami, I play. Bahuvachane, vayam kridamaham. Vayam kridamaham. प्रथमं वाक्यम् अहं नृत्यामि. बहुवचने वयं नृत्यामः. नृत्यति, नृत्यतः, नृत्यन्ति, नृत्यसि, नृत्यतः, नृत्यथा, नृत्यामि, नृत्यावः, नृत्यामः. अहं नृत्यामि, आवां नृत्यावः, वयं नृत्यामः. त्वं पठसि. बहुवचने त्वं युवां यूयं. Is it? यूयं, see here. त्वं युवां यूयं. यूयं. यूयं पठथ. पठति, पठतः, पठन्ति, पठसि, पठथः, पठथ. त्वं पठसि, युवां पठथः, यूयं पठथ. उत्तरमस्ति त्वं पठसि, बहुवचने यूयं पठथ. तृतीयं वाक्यं युवां गच्छतः. युवां गच्छतः. मध्यमं पुरुष द्विवचनं. एतस्य एकवचने त्वं गच्छसि. You should write त्वं गच्छसि. अस्माकं पुस्तकानि. अस्माकं पुस्तकानि. अस्माकं पश्यन्तु. अस्माकं बहुवचनम्. एतस्य एकवचनं मम. किं लेखनीयं?
मम पुस्तकम् एकवचने मम पुस्तकम् तव गृहम् तव गृहम् षष्ठी विभक्ति एकवचनम् एतस्य द्विवचने किं भवति पश्यन्तु तव युवयोः युवयोः गृहे युवयोः गृहे पुनः एकवारं वदामि अहं नृत्यामि बहुवचने वयं नृत्यामः त्वं पठसि बहुवचने यूयं पठथ युवां गच्छथः एकवचने त्वं गच्छसि अस्माकं पुस्तकानि एकवचने मम पुस्तकं तव गृहं द्विवचने युवयोः गृहे तृतीयः अभ्यासः कोष्टकात् उचितं शब्दं चित्वा रिक्तस्थानानि पूरयता पठामि पठामि इति उत्तमपुरुष एकवचनम् अतः अहं पठामि आन्सर् इस् अहं गच्छथः गच्छति गच्छतः गच्छन्ति गच्छसि गच्छथः त्वं युवाम् आन्सर् इस् युवाम् एतत् डैश पुस्तकम् this is to me book or this is my book so this is answer is my एतत् मम पुस्तकम् एतत् मम पुस्तकम् डैश क्रीडनकानि क्रीडनकानि means toys they are your toys युष्माकम् युष्माकम् क्रीडनकानि these are all your toys अनन्तरं छात्रे स्वः आवां स्वः इति द्विवचनं मः इति बहुवचनम् अत्र आवां छात्रे स्वः इति भवति आवां छात्रे स्वः अवगतम् आवां छात्रे स्वः अनन्तरं चतुर्थः अभ्यासः अधोलिखितानि पदानि आधृत्य सार्थकानि वाक्यानि रचयताम् डिपेंडिंग अपॉन दिस please make the sentence once again I am telling you any name comes it is balakah or saha balika then ti balakau tah balakaah anti tvam when the sentence starts with tvam it ends with si tvam si yuvam thah yuyam tha aham me avam vah vayam mah understood any sentence starts with tvam it ends with si if it is tvam yuvam yuyam tvam si yuvam tah yuyam tha now the sentence is starting with yuyam so what will come yuyam tha will come tvam si yuvam tah yuyam tha so what is there namsyatha you will salute whom do you salute is it lekham article shikshikam teacher doordarshanam tv katham pustakam chitrani so the easy one is yuyam shikshikam namsyatha yuyam tha then vayam is there it will end with maha is it vayam चित्राणि रचयामः वयं चित्राणि रचयामः युवां both of you thah will come युवां किं करिष्यथा युवां कथां कथयिष्यतः युवां कथां कथयिष्यतः when it starts with aham it will end with me aham doordarshanam pashyami I see television aham doordarshanam pashyami tvam when it is starting with tvam it will end with the c tvam where is c
Lekham. Lekishyasi. You will write the story. Lekham. Lekishyasi. Tvam. Lekham article. You will write the article. Avam vaha. Avam katham patishyavaha. Avam katham patishyavaha. Hope you understood very well. Again, mama means mine, tava means yours, avayoho means both of ours, yuvayoho means both of yours, asmakam means ours, yushmakam means yours. Is it? Etat tava pustakam. Tava. युवयोः बुद्धिः स्थिरा. एषः एषः युष्माकं देवालयः. तव युवयोः युष्माकम्. अगेन् एषा. एषा मम शिक्षिका. शी इस् मै टीचर्. संस्कृतं. संस्कृतम् अस्माकं भाषा. संस्कृतम् अस्माकं भाषा. एतानि आवयोः चित्राणि. एतानि आवयोः चित्राणि. सिक्स्थ वन. एकवचनं द्विवचनं बहुवचनं लेखनीयम्. त्वं लेखं लेखिष्यसि. as I told you, त्वं युवां यूयं. when त्वं see, युवां थः, यूयं थ, it will come. Is it? अत्र पश्यामः. त्वं लेखं लेखिष्यसि. युवां लेखं लेखिष्यथः. यूयं लेखं लेखिष्यथ. अहं वस्त्रं धारयिष्यामि. आवां वस्त्रे धारयिष्यावः. वयं वस्त्राणि धारयिष्यामः. अहं पुस्तकं पठिष्यामि. आवां पुस्तके पठिष्यावः. वयं पुस्तकानि पठिष्यामः. सा फलं खादति खादिष्यति. ते फलं खादिष्यतः. This is the wrong. This ta should be small one. ते फले खादिष्यतः. ताः फलानि खादिष्यन्ति. ताः फलानि खादिष्यन्ति. मम गृहं सुन्दरम्. आवयोः गृहे सुन्दरे. अस्माकं गृहाणि सुन्दराणि. अस्माकं गृहाणि सुन्दराणि. त्वं गमिष्यसि. युवां गमिष्यथः. यूयं गमिष्यथ. पुनरेकवारं वदामि. त्वं लेखं लेखिष्यसि. युवां लेखं लेखिष्यतः. यूयं लेखं लेखिष्यथ. अहं वस्त्रं धारयिष्यामि. आवां वस्त्रे धारयिष्यावः. वयं वस्त्राणि धारयिष्यामः. अहं पुस्तकं पठिष्यामि. आवां पुस्तके पठिष्यावः. वयं पुस्तकानि पठिष्यामः. सा फलं खादिष्यति. ते फलं खादिष्यतः. तः स्माल् ता. ताः सा ते ताः. ताः फलानि खादिष्यन्ति. मम गृहं सुन्दरम्. आवयोः गृहे सुन्दरे. अस्माकं गृहाणि सुन्दराणि. त्वं गमिष्यसि. युवां गमिष्यथ. युवां गमिष्यथः. यूयं गमिष्यथ. लास्ट एक्सरसाइज. एकवचनपदस्य बहुवचनपदं, बहुवचनपदस्य एकवचनपदं च लिखत. इफ इट इज इन सिंगुलर, राइट द प्लूरल. इफ इट इज प्लूरल, राइट द सिंगुलर. सः, ते, ताः, सा. त्वं, यूयं. त्वं, यूयं. एताः, एषा.
एताः येषां तव युष्माकम् अस्माकं मम तानि तत् तानि तत् पुनरेकवारं वदामि सः ते ताः सा त्वं यूयम् एताः येषां तव युष्माकम् अस्माकं मम तानि तत् एवं क्रीडास्पर्धाः इति पाठस्य अभ्यासः समाप्तः अस्ति। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादः।